गणेशाय नमः। ओम श्री सरस्वत्यै नमः। अथ श्री सूक्तम्। ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः। ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यमिन्देयं गामश्चम्पूरुषाणहम्। अस्मपूर्वां रथमध्यां हस्तिनादप्रमोदिनीम् ॐ श्रियं देवीमपह्वये श्रीर्माद्देवी योषिताम्। तां श्वस्मितां हिरण्यप्राकार मार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मस्थितां पद्मवर्णां तामिहोपह्वये श्रियम्। चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मनीमीं शरणमहं प्रपद्ये। अलक्ष्मीर्मे नक्षितां तां वृणे। आदित्यवर्णे तपसोऽधिजात वनस्पतिस्तववृक्षोऽथविल्वः तस्य फलानि तपसा नुदन्तु या अन्तरायाश्च बाह्या अलक्ष्मीः। उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मिन् राष्ट्रेऽस्मिन् कीर्तिमृद्धं ददातु मे। क्षिप्तिवासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान् नृडतमे गृहात्। द्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियम्। मनसः काममागूतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्यामहि श्रीश्रयतां यशः। कर्दमेन प्रजा भूता वैशम्भव कर्दमा श्रियं वासय मे कुवे मातरं पद्ममालिनीम्। आपासदन्तु स्निग्धानि चिकिलीतव मे गृहे नीचदेवीं मातरं श्रियं वासय मे कुले। आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः। आर्द्रां व्याकरणीं विष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः। ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यश्वान् विन्देयं पुरुषाणः। यस्तु प्रयतो भूत्वा जुह्यादाज्यमन्वहम् सुप्तं पञ्चदशस्यं श्रीकामसत्यं जपे। एकामस्ततं जपेत् हरिः ओम् अथ श्रीलक्ष्मीसूक्तः। पद्मानने पद्मपि पद्मपत्रे पद्मप्रिये पद्मदलायताक्षी प्रिये विष्णुमनोनुकूले तत्पादपद्मं मयि सन्नतस्त्वा। पद्मानने पद्मौरु पद्माक्षी पद्मसम्भवे तन्मे वृद्धि पद्माक्षी येन सौख्यं लभाम्यहम्। अस्मदायै गोदायै धनदायै महाधने धनं मे दुःखतां देवी सर्वकामाश्च देहि मे। पुत्रपौत्रधनं धान्यं हस्तस्वास्वतरीरथं प्रजानां भवसे माता आयुष्मन्तं करोतु मे। धनमग्निर्धनं वायुर्धनं सूर्योधनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणो धनमश्विना। वैनते सोमं पिब सोमं विवृतवृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः। मात्सर्यं न लोभो नासुभामतिः भवन्ते कृतपुण्यानां भक्त्या श्रीसुप्तजापिनां। सरसिजनिलये सरोजास्ते सबलधरां सुखकण्ठमाल्यशोभे भगवते हरिवल्लभे मनोगे त्रिभुवनभूतिकरी प्रसीद मह्यम्। विष्णुपत्नीं च मां देवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं भूमिं नमाम्यच्युतवल्लभाम्। महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। आनन्दः कर्दमः श्रीदश्चिकिलीतमितविस्तृतः वृषजाद्या पुत्राश्च श्रीदेवी देवतामता। कृतरोगादिदारिद्र्यं पापं चापमृत्यवः भयशोकमनस्तापनश्चन्तु सर्वदा। वीरवर्चस्वमायुष्यमारोग्यमाविधात् पावमानं महीयते धनं धान्यं वसुं पुत्रलाभं संवत्सरं दीर्घमायुः। दीर्घवेदोक्तं श्रीसुक्तं सम्पूर्णम्। हरि ओम।